श्रीकुमारकवचम् ॐ नमो भगवते भवबन्धहरणाय सद्भक्तशरणाय शरवणभवाय शांभवविभवाय योगनायकाय भोगदायकाय महादेवसेनावृताय महामणिगणालङ्कृताय दुष्टधैत्यसंहारकारणाय दुष्क्रौञ्चविदारणाय त्रिशूलगदाखड्गखेटकपाशाङ्कुशमुसलप्रासतोमरवरदाभयकरालङ्कृताय शरणागतरक्षणदीक्षा धुरन्धरचरणारविन्दाय सर्वलोकैकहत्रे गुह्याय कुक्कुटाध्वजाय कुक्षिस्थाखिलब्रह्माण्डमण्डलाय आखण्डलवन्दिताय हृदेन्द्र अन्तरङ्गाब्धिसोमाय सम्पूर्णकामाय निष्कामाय निरुपमाय निर्द्वन्द्वाय नित्याय सत्याय शुद्धाय बुद्धाय मुक्ताय अव्यक्ताय अबाध्याय अभेद्याय असाध्याय अविच्छेद्याय आद्यन्तशून्याय अजाय अप्रमेयाय अवाङ्मानसगोचराय परमशान्ताय परिपूर्णाय परात्पराय प्रणवस्वरूपाय प्रणतार्तिभञ्जनाय स्वाश्रितजनरञ्जनाय जय जय रुद्रकुमारा महाबलपराक्रम त्रयस्त्रिंशत्कोटिदेवतानन्दकन्द स्कन्द निरुपमानन्दा मम ऋणरोगशत्रुपीडापरिहारम् कुरु कुरु दुःखातुमानन्दयानन्दय नरकभयान्मामुद्धर उद्धर संसृतिक्लेशसी हि तम् माम् सञ्जीवय सञ्जीवय वरदोऽसि त्वम् सदयोऽसि त्वम् शक्तोऽसि त्वम् महाभुक्तिम् मुक्तिम् दत्त्वा मे शरणागतम् मां शतायुषमव भो दीनबन्धो दयासिन्धो प्रसीद प्रसीदप्रसीद सुप्रसन्नो भव वरदो भव सुब्रह्मण्यस्वामिन् ॐ नमस्ते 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 नमः इति कुमारकवचम् देवकृतश्रीकुमारस्तुति देवाऊचुः नमः कल्याणरूपाय नमस्ते विश्वमङ्गला विश्वबन्धो नमस्तेस्तु नमस्ते, नमस्ते विश्वभावना नमोऽस्तु ते दानववर्यहन्त्रे बाणासुरप्राणहराय देवा प्रलम्बनाशाय पवित्ररूपिणे नमो नमः शङ्करताततुभ्यम् त्वमेव कर्ता जगतां च भर्ता त्वमेव हर्ता शुचिजप्रसीद प्रपञ्चभूतस्तव लोकबिम्बः प्रसीद शम्भात्मजदीनबन्धो देवरक्षाकरस्वामिन् रक्षणः सर्वदा प्रभो करुणाकर हत्वा ते तारकम् दैत्यम् परिवारयुतं विभो मोचिताः सकलादेवापिपद्भ्यः परमेश्वर इति श्रीशिवमहापुराणे रुद्रसंहितायां कुमारखण्डे द्वादशोऽध्याये तारकवधानन्तरं देव्यैकृतकुमारस्तुतिः